श्री गणेशाय नमः। ॐ अस्य श्री रुद्राध्याय महामंत्रस्य अघोरऋषि अमृतास्तुपछन्द संघर्षणमूर्ति स्वरूपो योषावादित्य सैव रुद्रो देवता। ॐ नमस्ते रुद्र इति बीजम्, ॐ नमः शिवाय इति शक्ति, शिवतराय इति कीलकम्। श्रीरुद्राध्याय महामंत्र जपे विनियोग अथ ऋष्यादि न्यास। ॐ अघोर ऋषये नमः शिरसि, ॐ अमृतानुस्तुप छन्दसे नमः मुखे, ॐ शंकरशन मूर्तिस्वरूपो योषावादित्य सैष रुद्रो देवतायै नमः हृदये। ॐ नमस्ते रुद्र इति बीजाय नमः गुह्ये, ॐ नमः शिवाय इति शक्तये नमः पादयोः, ॐ शिवतराय इति कीलकाय नमः इत्यस्रम्। ॐ श्रीरुद्राध्याय जपे विनियोगाय नमः सर्वाङ्गे अथ करोन्यास। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः, ॐ दर्शपूर्णमाशात्मने तर्जनीभ्यां नमः, ॐ चातुर्माशात्मने मध्यमाभ्यां नमः, ॐ ज्योतिष्ठात्मने अनामिकाभ्यां नमः, ॐ निरूढे पशुबन्धनात्मने कनिष्ठकाभ्यां नमः, ॐ सर्वकर्तात्मने करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिन्यास। ॐ अग्निहोत्रात्मने हृदयाय नमः, ॐ दर्शपूर्णमाशात्मने शिरसे स्वाहा, ॐ चातुर्माशात्मने शिखायै वर्षत, ॐ ज्योतिष्ठात्मने कवचायहम्, ॐ निरूढे पशुबन्धनात्मने नेत्रत्रयाय वौषट, ॐ सर्वकर्तात्मने अस्त्राय फट। अथ ध्यानम्। ॐ महापाताळनभस्थलम् त्रिभुवनम् ब्रह्माण्डमौलीश्वरात् ज्योतिष्वादिगलिङ्गमौलिविलसान् पूर्णेन्दुराकामृतैः अश्रोकामृतमेषमेव मनीषम् रुद्रानुवाकान् पठन् ध्याये दीप्तितशुद्धये धृतपदम् विप्रो विशुञ्चे शिवम्। ॐ ब्रह्माण्डम् व्याप्तदेहायमभसितु विचरा पाशपाना भुजङ्गै कण्ठे कालाकबर्दा किरीडित रुचिरा छन्दतो दण्डहस्ताम् अक्षारुद्राक्षमाला प्रकटित विभया शम्भवामूर्तिभेदा रुद्राक्षम् रुद्रसूक्तम् प्रकटित विभवान् न प्रयच्छन्तु सौख्यम्। ॐ प्रालेयामलबिन्दुकुन्दधवलम् गोक्षीरफेनप्रभम् भस्माद्यम् गमनम् गदेहदमनम् ज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैः प्रव्यर्चितम् योगिभिर्वन्देऽहम् शकलम् कलम् करहितम् प्राणोर्मुखम् पश्चिमम् पश्चिममुखध्यानम्। ॐ गौरम् कुङ्कुमपिञ्जरम् शुतिलकम् व्यापाण्डुगल्लस्थलम् भ्रुविक्षेपकटाक्षवीक्षलसत् संसिक्तवर्णोत्फलम् स्निग्धम् बिम्बफलीधरम् प्रशितम् लीलालकालम् कृतम्
వందే పూర్ణ శశాంక మండల నిభం వక్రం రహస్యోత్తరం ఉత్తరముఖ ధ్యానం ఓం కాలాభ్ర భ్రమరాంజనాచల నిభం వ్యావృత్తి పింగే క్షణ మర్ధే ద్వంద్వ నిస్త్రదాం సుదశనం ప్రోద్భిన్న ద్వనిష్ట్రాకురం శర్ప ప్రౌత కపాల శుక్తి శకలం వ్యాకీన సచ్చేఖరం వందే దక్షిణమీశ్వరస్య జటిలం భ్రూభంగ రౌద్రం ముఖం దక్షిణముఖ ధ్యానం ఓం సంవర్తారు ప్రతప్త కనకం సంసిద్ధ తేజోరుణం గంభీరస్మితి నిస్రతో ప్రదశనం ప్రోద్భాసితాభ్రాధరం ఓం బాలేందూద్రతిలౌలపింగ జటలా భార ప్రబద్ధౌరగం వందే శుద్ధ సురాసురేశ నిమితం పూర్వం ముఖం శూలినః పూర్వముఖ ధ్యానం ఓం వ్యగ్రావ్యక్త గుణోత్తరం సువదనం షడ్వింశ తత్వాధికం తస్మాద్దుర్గజ వక్రమక్షయమితి ధ్యేయం సదా యోగిభిః వందే తామసవర్జితేన మనసా సూక్ష్మాజ సూక్ష్మం పరం శాంతం పంచమమీశ్వరస్య వదనం కం వ్యాపి తేజోమయం ఇత్యూర్ధ్వవక్త్రధ్యానం వినా భస్మా త్రిపుండేన వినా రుద్రాక్షమాలయా పూజితోపి మహాదేవో నస్యాత్తస్య ఫలప్రదః తస్మాత్ మృదాపి కర్తవ్యం జలాటైవై త్రిపుండ్రకం ఓం హుం నమః ఇది రుద్రాక్షాం ప్రత్యేకం అభిమంత్య మాలాం ధారయేదిత్యుక్తం తత్రైవ పూజాధికారార్థం పంచాక్షర జప ఉక్తస్తత్రైవ భవిష్యే మహాపాతకియుక్తో వా మంత్రస్యాస్య జపే యథా అధికారీ భవేత్ సర్వం ఇతి దేవో బ్రవీత్ శివః సర్వసృష్టి నీల సూక్తం చ పునః షోడశమేవ చ ఏష తే ద్వే నమస్తే ద్వే నతం విద్వయమేవ చ నీదుష్టమేది చత్వారి వయం చ వశు సంశయా శతరుద్రీ సమాఖ్యాతా యుజుర్వేదేన భాషితా వేద వేదాది రామాశ్చ రామ రామాత్మకైకతా ద్వౌ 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 మంత్రౌ ప్రతక్ ప్రోక్తౌ నమకే చమకే తథా ఇత్యేవ పాఠ సమీచీనం ఓం ఇది ధ్యాత్వా మాంసోపచారై సంపూజ్య ఓం హరి ఓం మాచ్ఛందా ప్రమాచ్ఛందా ప్రధిమాచ్ఛందో అశ్రీవాయుఛ్ఛందా పంగవిశ్ఛందాష్మిగఛందో బ్రహదీఛందో నుష్టుభఛందో విరాట్ఛందో గాయత్రీఛందసృష్టుభఛందో జగదీఛందః ప్రదివీఛందౌందరిక్షందౌ ద్యౌఛందః తమాశ్చందౌ నక్షత్రానిఛందౌ వాక్ఛందౌ మనశ్చందః రాగశ్చందౌ హిరణ్యంఛందౌ గౌఛందౌ యాశ్చందౌ సఛందః ప్రాణాయుష్మాణాయుష్మా వ్యాణాయుష్మా అంబై అంబికై బాలికై నమానయతి కశ్చన సదస్య శుభకః సుభద్రీకాంగాంబీలవాసినీ గణానంత్వా గణవతి గౌం వవామహే ప్రియానంత్వా ప్రియవతి గౌం వవామహే నిధీనంత్వా నిధిపతి గౌం వవామహే వశౌ మమ ఆహమజాని గర్వధమాత్వమజాసి గర్వధం గాయత్రీ దిష్టభుజాగత్యా నిష్టపంగత్యాశౌ ప్రయత్నీయాగకుశూచీ శమ్యంతు త్వా ద్విపదాశ్చ దుగ్పదాస్త్రిపదాశ్చ ఖడ్పదాః విచ్ఛందాశ్చ సచ్ఛందాః శూచీ శమ్యంతు త్వా స
सौमा सच्छन्दसराव्रतः सः प्रमारेखयः सप्तदैव्याः पूर्वेखां पन्थाम् अनुदृश्य धीरान्वालैर्विरैरत्यौ नरस्मिन् जयाग्रतौ दूरमुदैति दैवं ददुसुप्तस्य तथैवैति दूरङ्गमञ्जौति खञ्जौतिरैकं तन्मयि मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशौ मनीषिणौ यज्ञे कृण्वन्तर्विदधैकुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मयि मनः शिवसङ्कल्पमस्तु यत्र ज्ञानमुदचेतौ द्रातुश्च दिव्यौ तिरन्तिरन्तरमृतं प्रजासु यस्मान्नरदे किञ्चन कर्म क्रियते तन्मयि मनः शिवसङ्कल्पमस्तु येनैदं भूतं भुवनं भविष्यपरिग्रहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मयि मनः शिवसङ्कल्पमस्तौ यस्मिन्द्रजौ श्यामजोघ्नुगि यस्मिन् प्रतिष्ठितारथना भाविवारा यस्मिन् चित्तग्रं सर्वमौतं प्रजानं तन्मयि मनः शिवसङ्कल्पमस्तौ सुहारधिरश्वानिव जन्मनुखियां नैनीयते भिषुर्वाजिनैव विप्रविष्टं यदधिरञ्जविष्ठं तन्मयि मनः शिवसङ्कल्पमस्तु ॐ इति श्रीरुद्रजाति प्रथमोऽध्यायः ॐ सहस्रशीरेखा पुरुष सहस्राक्ष सहस्रपान् सर्वौमिघ्नौ सर्वतस्तत्वात्यधिष्ठद्दशाङ्गुलम् पुरुषैवैरग्नौ सर्वं यद्भूतं यच्च भाव्यम् उदामृतदुष्येषाणौ जगन्नैनातिरोहति एतावानस्य महिमादौज्यायांश्च पूरुख पादोऽस्य विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादुर्द्वौ दैतपुरुषः पादोऽस्यैहावर्तुनः तदौ विकुञ्य ग्रामस्तासनानशनेऽभि तदौ विराडजायदद्विराजौ अधिपूरुख शयादौ अत्यर्जलपश्चाद्भूमिमथौ पुरः तस्माद्ज्ञाः सर्वहुता सम्प्रदं प्रखराज्यं पशुस्ताञ्जग्रैवायव्यानारण्याग्राम्याश्च ये तस्माद्ज्ञाः सर्वहुतरच श्यामानि जग्निरै छन्दाग्नोषि जग्निरै तस्माद्यजुस्तस्माद्दजायतौ तस्मादश्वादायं तदेकै चौभयादतः गावौ अजग्निरै तस्माद्दस्माज्जादा अजावयः तञ्जन्यं वरायि प्रोक्षं कुरुखं जातमग्रतः तेन देवायजन्त साध्यारगयश्च ये यत्पुरुखं यदरु कतिधाव्य कल्पयन् मुखं किं स्याशीत् किं बाहू किमूरूपादा उच्येते ब्राह्मणोऽस्य मुखमाशीद् बाहूराजन्यः क्रतः ऊरू तदस्य जदृश्य पद्र्याग्निशूद्रो अजायत चन्द्रमा मनसो जातचक्षो सूर्यो अजायत स्तोत्रद्वायश्च प्राणश्च मुखादग्निरजायत नाभ्याशीदन्तर्क्षघ्नौ शीर्ष्णौद्यौ समवर्तत तद्व्याम्भूनिर्दिशः श्रोत्रा तथा लोकाङ्गकल्पयम् यत्पुरुषेण हरिखा देवायज्ञमतन्वतौ वशं दोष्याशीराज्यं ग्रीकमयदमः शरद्दवेः सप्ताश्यासं परिधाय स्त्री सप्तसमिदः क्रेताः देवाजिज्ञं तन्वान अबध्नं पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् हेयनाकं महिमानः सजन्त यत्र पूर्वै साध्याः सन्ति देवाः अद्व्यशम्प्रत पृथिव्यैरसा च विश्वकर्मणः समवर्तदाग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्तिष्य देव त्वमाजानमग्रे
वेदाहमेतं पुरुषं महंतमहादित्यवर्णं तमसा परस्तां तमेव विदित्वादिमत्युमेति नान्यः बन्धः विद्यते यनाय प्रजापतिश्चरति गर्भेयं तरजायमानो बहुधा विजायते तस्य यौनिं परिपश्यन्ति धीरा तस्मिन्हतस्तर्भुवनानि विश्वा यो देव्यातपति यो देवानां पुरोहिता पूर्वो यो देवेभ्यो जातो नमोरुचाय ब्राह्मये तुजं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्या तस्य देवा अशन्वशे ॐ श्रीश्च ते लक्ष्मीश्च पद्म्यां बहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् कृष्णन्निघाणं मैघाण सर्वलोकं मैघाण ॐ श्रीरुद्रौ जापि द्वितीयोऽध्यायः ॐ आशौ शिशानौ वृषभौ न भीमौ गणागणाक्षौ वनश्चरगणीनां शङ्क्रन्दनौ निमिघैकवीरा शतघ्नौ सेनाजयस्ताकमिन्द्रः शङ्क्रन्दनेन निमिखेन जिष्णुना दुत्कारेण दुश्च्यवनेन जिष्णुना तनिन्द्रेण जयत तत्सहद्वं युधौ नरायिकुवस्तेन कृष्णा सायिकुवस्तैः शनिघं घिभिर्वशी शग्नौ सृष्टा सायुधा इन्द्रौ गणेन शग्नौ सृष्टा जस्तोमपापौ सद्युग्रधन्वा प्रतिहिताभिरस्तान् बृहस्पते परिदीयारथे न रक्षो वा मित्राङ्गपबाधमानः प्रभञ्जन् सेना प्रमृणौ युधाय यन्नस्माकमिद्यवितारथानां बलविज्ञायस्तवीरः प्रवीरः शश्वान्वाजी समानौग्रः अभिवीरौ अभि सत्वासहौ या जैत्रमिन्द्ररथमातिष्ठगोवित गोद्रविदं गोविदं दुद्रबाहुं जयन्तमिद्म प्रमृणन्तमौजसा इमग्गौ च जातानुवीरयध्वमिन्द्रगौ शखायौ अनुषग्गौरभध्वम् अभिगोत्राणि शशागाहमानौ दयौ वीरः शतमन्युरिन्द्रः दुश्यवनः प्रदनाघालिद्योऽस्माग्गौ सेनावतु प्रयस्तु इन्द्रा शान्दैरा बृहस्पतिर्दक्षिणाजज्ञः पुरयितु सोमः देवसेनानामभिभञ्जदीनां जयन्तीनां मरुदौ यन्त्वग्रम् इन्द्रस्य वृष्णौ वरुणस्य राज्ञादित्यानां मरुदग्ं सर्वग्रम् महामनसां भुवन् च वाणां गोखो देवानां जयदामुदस्तान् उद्धरखय मघवन्नायुधान्यस्तत्त्वनां मामकानां मनाघुषि पर्वत्र हन्वादिनां वादिनां निद्रदानां जयताञ्जन्तुकौखा अस्माकमिन्द्रः समृदैर्भुद्वजैवस्माकं जायिकावस्था जयन्तु अस्माकं वीरा उत्तरै भवन्तस्माङ्गुदैवावतारेभो अमीखां चित्तं प्रतिलोभयन्ति ग्रहाणङ्गानि वै परैः अभिप्रै नृदास्तुशोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टापरापद सर्वे ब्रह्मशग्गंशिते दक्षामित्रान् प्रपद्यस्व मामीखां कञ्चनौच्छिकः प्रेता जयदा नर इन्द्रो वा शर्म गच्छतु उग्रावशन्तु भावौ न दृत्या जदासतौ असौ जाशैनामरुदा परेघामव्यैतिनौ जदापतमानां ताङ्गौ वततमशापप्रदेन जधामीघान्यौ अन्यन्यजानन् यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदिति शर्म यच्छत विश्वाः शर्म यच्छतु मर्महणि दैवर्मणाच्छादयामि सौमस्तारायामृतेनानुस्तां पुरोर्वरीयौ वरुणस्ते क्रणौ तु जयं तन्त्वानुदेवा मदन्तु ॐ श्रीरुद्रजाप्ये तृतीयोऽध्यायः ॐ विभ्रात।
सौम्यम मद्वायुर्दधावृत पातयूतो जो अभिरक्षमाणा प्रजापुपौपुरुधाराजति उद्यंजात वेद सन्देव महंति कैतवादृशे विश्वाय सूर्यम जैना पावक चक्षण्यंतनांगनु तम वरुण पश्यसी दैव्या वक्रजुवागतघौरधेन सूर्यत्वजा मद्वाजिघौ शमंजाधे तम प्रत्नधायं वैनश्चित्रं देवानां तम प्रत्नधा पूर्वधा विश्वधैमध्येष्टदा तंबरैकलग्न सर्विदं प्रदीचीनं व्रजनन्दौ वसैधुनिमा सुञ्जयन्तमनुयाशु वर्धसे अयं वैनश्चौदयत्कृष्णिगर्भाज्यौ तर्जरायौ रजसौ विमाने इमवाग्नुसङ्गमे सूर्यस्यशिशं न पुत्रामतिभिरिहन्ति चित्रं देवानां मुदघादनी कञ्चक्षमित्रस्य वरुणस्याग्नेः आप्राद्या वा प्रदिवीयं दर्क्षघ्नौ सूर्यात्मा जगतस्तस्थौकश्च आनैरा ब्रवीदवेषु विश्वानरा शविदा देवैतु अभि यथा जुवानौ मस्तदानौ विश्वं जगदभिवित्वे मणिखौ यदद्यकच्च वृत्रहं नुदगा अभिशूर्यौ सर्वन्तानिन्द्रते वशे तरणि विश्वधरशतौजौ तिक्रदसि सूर्यौ विश्वमाभाशिरोचनम् सूर्यस्य देवत्वं तन्माहित्वं मृत्याक्रदौर्वितदघौ चञ्जभारौ यदेदयुक्त हरिदा सदस्ताद्दाद्रात्रीवासस्तनुते शिमश्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यौ रूपं क्रणुदद्यौ रूपस्थे अनन्तमन्युद्रशदस्यपाय कृष्णमन्युद्धरिदा शम्भरन्ति मन्मांगसि सूर्यबलादित्यमहांगसि मास्ते शतौ महिमापनस्यते देवमांगसि वसूर्यस्रवशा महांगसि शत्रा देवमांगसि मन्ना देवानामशुभ्यः पुरोहितौ विभुज्यौ तिरदाभ्यं सायं दैव सूर्यं विश्वेनेन्द्रस्य भक्षतौ वसूनि जाते जनमानौ जदा प्रतिभागं नदीधिमः अद्या देवा उदिता सूर्यस्य निरघौ अशा पिप्रदा निरवद्यात् तन्नौ मित्रौ वरुणौ मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णैनरजदा वर्तमानौ निवेशयं न मृतं मृत्यं च हिरण्ययेन शविदारथेन देवो जातिभुवनानि पश्यन् ॐ श्रीरुद्रजाप्ये चतुर्थोऽध्यायः ॐ नमस्ते रुद्रमन्यभावदौदै कवे नमः बाहुभ्यामुदरे नमः यादे रुद्रशिवादनुरघौरापापकाशिनी तया नस्तन्वा सन्दमया गिरिशन्दा विजाकशी जामिघं गिरिशन्दास्ते विवर्गस्तवे शिवाङ्गिरित्रदां कुरु मायिकंसीपुरुहं जगदं शिवेन वदसत्त्वा गिरिसाच्छावदामशी यथानां सर्वमिज्जगद यक्ष्मघं सुमनाशतो अध्यवो चदधिवक्ता प्रथमौ दैव्यौ विखगम् अहिंश्च सर्वाञ्जं भयं सर्वाश्च जातु धाम्यौ धराशि पराशुवौ अशौ यस्ताम्रौ वरुणौ तमब्रौ सुमङ्गलः ये जैनघौ रुद्राभिदौ दिक्षुस्विता सहस्रसौ वैखाग्नुहैडैमहे असौजौ वसर्पतिनीलग्रीवौ विलोविदा उतैनङ्गौ वा अदृशं न दृशं नुदार्जौ सदृष्टौ मृडयादिनाम्
नमोस्तु नीलग्रीवाय सहस्राक्षाय मीडुकै अथौजेयस्य सत्वानौ हन्तेभ्यौ करं नमः प्रमुञ्च धन्वनस्त्वमुभयौ राज्ञौर्द्यां याश्च देयस्तैखवः पराधा भगवौ वपौ विजयन्दनौ गवर्दिनौ विशल्यौ बाणवाङ्गुतौ अनैशं नश्य जायिखवा वृष्य निखङ्गदे या दे दृष्टमस्ते बभूव दे धनु तयास्मान् विश्वतस्त्वमयक्ष्माया परिभुजौ परिदे धन्वनौ हेतिरस्मान् वृणक्त विश्वतौ अथौ जायिकोदिस्तवारे यश्मं निधेतम् आवदत्य धनुष्वघ्नौ सहस्राक्षसदेहुदे निशीर्यशल्याणां मुखा शिवौ नाशुमनाभवौ नमस्तायुधायाना ददाय दुष्णवे उभाभ्यां नुददे नमो बाहुभ्यां तव धन्वने मानौ महान्तमुतमानौ वर्भकं मानौ क्षन्तमुतमानौ क्षिदम् मानोद्वदी पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिखा मानस्तोगे तनये मानायुखि मानो गोकुमानो अश्वे कुरीरिखा मानो वीरं निद्रभामिनो अधीरे अविकमन्दः सदमित्वा हवामहे नमो हिरण्यमाहवेशे नान्यै दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्य पशूनां पतये नमो नमः षड्भिञ्जराय त्विखीमते पथीनां पतये नमो नमो रो हरिकेशायोपवीदिने पुष्टानां पतये नमो नमो बग्लुषाय व्याधिनिर्नानां पतये नमो नमो भविष्यैत्यै जगदां पतये नमो नमो रुद्राय तदायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहितायस्तपदये वृक्षाणां पतये नमो नमो सुगन्धये वारिवस्कृतायौ खदीनां पतये नमो नमो मन्त्रिणै वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्गोखाया क्रन्दायते पत्तीनां पतये नमो नमः प्रश्नायतया धावते सत्त्वानां पतये नमो नमः शामानाय निव्याधिना व्याधिनीनां पतये नमो नमो निहङ्गिने ककुभायस्तेनानां पतये नमो नमो निचैरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिन इखुधिमते तस्कराणां पतये नमो नमः स्रगाभ्यो जिगाघ्नुषद्भ्यो मुष्णदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्जर्द्भ्यो विक्रन्तानां पतये नमः नम उष्णीघिने गिरिचराय कुलुञ्चानां पतये नमो नम इकुमद्यो धन्वायुश्चवो नमो नम आतन्वानिभ्य प्रतिदधानिभ्यश्चवो नमो नम आयुश्चद्यो सिद्धिश्चवो नमो नमो विसृजद्भ्यो विद्भ्यश्चवो नमो नमः स्वपद्भ्यो जागृद्भ्यश्चवो नमो नमः शयानेभ्य आशीनेभ्यश्चवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्चवो नमो नमः शभाभ्यो शभावदिभ्यश्चवो नमो नमो
तेभ्यो सपतिभ्यो नमो नम आव्याधिनीभ्यो विद्यन्तिभ्यश्चवो नमो नम उगणाभ्यस्तृग्धो अदीभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चवो नमो नमो ग्रस्येभ्यो ग्रस्तपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः शेनाभ्यो शेनानिभ्यश्चवो नमो नमो रथिभ्यो वरदेभ्यश्चवो नमो नमः शत्रुभ्यो संग्रहीतृभ्यश्चवो नमो नमो महद्भ्यो अर्भकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यो कर्महरेभ्यश्चवो नमो नमो निघादेभ्यो पुञ्जिष्ठैभ्यश्चवो नमो नमः स्वानिभ्यो मृगैभ्यश्चवो नमो नमः सभ्यो सपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशयाय च शिपिविष्टाय च नमो मीष्टमाय च सुमते च नमो ह्रस्वाय च वारस्वाय च वामनाय च नमो व्रते च बरहीयसे च नमो वृद्धा यज सवृद्धै च नमो ग्र्याय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्र्याय च शिप्याय च नमः ऊर्म्याय च वस्वशाम्न्याय च नमो नाधेयाय च द्वीप्याय च नमो ज्येष्ठ्याय च कनिष्ठाय च नमः पूर्वजाय च परजाम् य च नमो मध्यमाय चापगल्भाय च नमो जघन्या यजपुन्याय च नमः सौभ्याय च प्रतिसृजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावशाम्याय च नमोर्वृजाय च खल्याय च नमो वन्याय च वृक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुखेन यजाशुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च बरुधिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुव्याय दाहनन्याय च नमो दृष्णवे च प्रमृषाय च नमो निखङ्गिने चैकुदिमते च नमस्तीक्ष्णे भवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नाधेयाय च वैशम्दाय च नमः ऊप्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वृक्षाय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशे हरिकेभ्यो नमस्ताराय ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्याय च वर्जाय च नमः प्रतरणाय चोत्तरणाय च नमः स्तीर्थ्याय च कुल्याय च नमः सज्ञाय च भिन्याय च नमः शिखत्याय च प्रवाह्याय च नमः शिलाय च कक्षणाय च नमः कपर्दिने च पुनस्तये च नमः हिरण्याय च प्रपृथ्याय च नमो वृद्ध्याय च गोष्ठ्याय च नमस्तल्प्याय च गिद्याय च नमो मृद्याय च निविज्ञाय च नमः काट्याय च गब्बरिष्ठाय च नमः शुक्याय च हर्त्याय च नमः पाग्मसव्याय च रजस्याय च नमो लोप्याय चौलप्याय च नमः ऊर्व्याय च सूर्याय च नमः
पर्णाय च पर्णसदाय च नम उद्गुरमाणाय च विघ्नदे च नम आखिददे च प्रखिददे च नम इकुकृभ्यो धनुकृभ्यश्चो नमो नमो वा गिरिगेभ्यो देवानागुरदेभ्यो नमो विच्छिन्मत्केभ्यो नमो विक्षिणकेभ्यो नम आनर्हतेभ्यो द्रावे अन्धसत्पदे दरिद्रं नीललोहिता आशां प्रजानां मेघां पशूनां भैर्मारुं मौचना किञ्जनाममतो इमारुद्राय दवसे कपर्दिने क्षद्वीराय प्रभरामहे मती यथा समसद्विपदे चतुत्पदे विश्वं दुष्टं ग्रामे अस्मिन्ननातुरम् या देवृद्रशिवातनु शिवा विश्वावेघजी शिवार्दस्य वेघजी दयानो मृणजीवसे हरिणो रुद्रस्य हेतुर्वृणक्तुपरित्वैकस्य दुर्मतिर्गायो अवस्थिरामगवद्भ्यस्तानुक्वामि दुष्टो कायतनयाय मृड मीजुष्टमशिव तमशिवो न सुमना भव परमे वृक्ष आयुधं निराय कृतं वशान आचर पिनाकं विप्रलागै ओ विकीर्द्रविलो इत नमस्ते अस्तु भगवौ जास्ते सहस्रग्नौ हेतयोन्यमस्मन्निवपन्तु दाः शस्त्राणि शस्त्रो भवोस्तव हेतयाम् आसामीशानो भगवः पराचीनामुखाक्रदे असङ्ख्याता सहस्राणि जैरुद्रादिभूम्याम् एघाग्नुसहस्रयो जनैव धन्वानि तन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवाधि एघाग्नुसहस्रयो जनैव धन्वानि तन्मसि नीलग्रीवाः सितिकण्ठादिवग्नौ रुद्रा उपस्थिता एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा सर्वादक्षमाचरा एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि जय वृक्षे कुशक्पिञ्जरा नीलग्रीवाभिलोहिता एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि जय भूतानाम् अधिपतयो विशिखाशाकवर्तिना एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि ये पथां पतिरक्षय एलप्रदायुर्द्युतः एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति स्रगास्तानि गङ्गिणः एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि जैन्नैकुविद्यन्ति पात्रे कुबिभतो जनान् एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि जैतावन्तश्च भूयाग्नुसश्च दिशो रुद्राविदस्तिरे एकाग्नुसहस्रयो जनैव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जेति विजेखां वरखमिखव एभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशो द्वाः एभ्यो नमो अस्तु ते नौ वन्तु ते नौ मृडयं तु तेजं दिग्मौ यश्च नौ द्वेष्टितमे खाञ्जम्भै दद्मः नमोऽस्तु रुद्रेभ्यो जैन्तरिक्षे जेखां वातैखव एभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशो द्वाम् एभ्यो नमो वस्तु धेनौ वन्तु धेनौ मृडयं तु तेजं दिग्मौ यश्च नौ द्वेष्टितमे खाञ्जम्भै दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यं जैखामन्नमिघवः एभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोद्वा एभ्यो नमो वस्तु ते नौ वन्तु ते नौ मृडयं तु तेजं दिग्मौ यश्च नौ द्वेष्टितमे खाञ्जम्भै दद्मः इति रुद्रजाप्ये पञ्चमोऽध्यायः
पाव्यामुदते नमः यादै रुद्रशिवा तनूरघोरा पापगाशिनी दयानस्तन्वासन्दमया गिरिशन्दाभिजागशी यामिघं गिरिशन्दस्ते विवर्यस्तवै शिवाङ्गिरित्रदां कुरु मायिघंसीः पुरुखं जगद शिवेन भजदत्वा गिरिदच्छावदामसि यदानां सर्वं जगदयक्ष्मघं सुमनाशदम् अद्य वौ जलविभक्ता प्रथमौ दैव्यौ विगग अहिंश्च सर्वाञ्जं भयं सर्वाश्च जातु धाम्यौ धराची पराशुवौ असौ यस्ताम्रौ अरुण उतवब्रू सुमङ्गलौ जय जय नघौ रुद्र नबितौ दिक्षुश्रिता सहस्रथौ वैघाग्मुहैरयीमये असौ जौ असर्पति नीलग्रीवौ विलौ इदाउदैनङ्गौ पादृशं न दृशं नुदार्जः सदृष्टौ मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुहे अथौ जेयस्य सत्वानौ हन्तेभ्यौ करं नमः रामञ्च धन्वनस्त्वमुभयौ राज्ञौर्ज्यां याश्च देयस्तैकवा परादा भगवौ वपौ विजयन्धनौ गवर्दिनौ विशल्यौ वाणवाङ्गुदा अनेशं नश्यजायिखवा पुरुष्यनिखङ्गदे या ते धर्मीष्टमास्ते बभूवते धनु तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजौ परिते धन्मनो हेतिरस्मान् वैणक्तं विश्वदाम् अथौ जायिकोतिस्तवारे अश्मन्निदेहितम् आवतति अधनुष्पगौ सहस्राक्षशदे कुदे निशीर्य शल्याणां मुखा शिवौ न सुमना भवौ नमस्तायुधायानाददाय दृष्णवै उभाभ्याम् उददे नमो भाव्यां तव धन्मने मानौ महन्तमुदमानौ वर्भकं मान उक्षन्तमुदमान उक्षितम् मानौ वदीः पितरं मोत मातरं मानः प्रियास्तन्वौ रुद्ररीरिघौ मानस्तोगे तनये मान आयुखि मानौ गोकुमानौ वस्वै गुरीरिघौ मानौ वीरान् रुद्रभाविनौ अधीरै अविग्मन्त शतमित्वा वामये ॐ मेघते रुद्रभाग आद्रभाग सहस्वस्नाम्बिकया तन्दुस्वस्वाहिखते रुद्रभाग आगुस्ते पशुः अवरुद्रमदीमय्यवदेवं त्र्यम्बकं यधानौ वस्य सुस्कर्द्यधानः श्रेयसुस्कर्द्यधानौ व्यवसायात् नमस्ते रुद्रमन्यवहुतौ दैखवे नमः बाहुभ्याम् मुदते नमः या ते रुद्रशिवा तनूरघोरा पापगाशिनी तया नस्तन्वा सन्दमया गिरिशन्दाभिजागशी नदं विदाथ जयिमा जजानन्युद्युक्मा गमन्तरं बभूव नीहारेण प्रावृता जल्प्या चाशुतृप उक्त साश्चरन्ती विश्वकर्माद्यजनुस्तदेव आदिर्गन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौ खदीनामपाङ्गर्भव्यदधात् पुर्द्रा नीकृष्णमशिवतमशिवौ नाशुमना भव परमे वृक्ष आयुधं निधाय कृतं वशान आचर विना किं बिभ्रदागहि विगीर्द विलोहित नमस्ते अस्तु भगवौ जास्ते सहस्रगौ एतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रसौ भगवौ स्तव हेतयौ तासामीशानौ भगवः पराचीना मुखाक्रदे असङ्ख्याता सहस्राणि दे रुद्र अधिभूम्याम् एकाग्निसहस्रयौ जनेव धन्वानि तन्मसि वयग्ं सोमव्रते तव मनस्तनोऽङ्कुब्रदः प्रजावन्त शजेमयि एकते रुद्रभागः सहस्राम्बिकया तञ्जुगुस्तस्वाहैकतैरुद्रभाग आगुस्ते पशुः अवरुद्रमदीमय्यवदेवं त्र्यम्बकम् दधानौ वस्य सुस्कर्द्यधानः श्रेयसुस्कर्द्यधानौ व्यवसाययात् भेखजमसि भेखजङ्गविश्वाय पुरुषाय भेखजम्
सुखम मेखायमैख्य त्र्यंबकम यजामहे सुगंधम पुष्टिवर्धनम उर्वारुकमिव बंधनान्मर्त्योर्मुक्षीयमामृतान् त्र्यंबकम यजामहे सुगंधम प्रतिवेदनम उर्वारुकमिव बंधनादितो मुक्षीयमामुतः एतत्ते रुद्रावशं ते नमः परो मुजवतोति अवतत धन्वापि नागावशकृतिवाशाहिग्रं सन्ना शिवोति त्रायुघं यमदग्नेः कश्यपस्य त्रायुघं यद्देवे कुत्रायुघं तन्नो अस्तु त्रायुघं शिवो नाम शिश्वदिदिस्ते पिता नमस्ते अस्तु मामाग्रंसीः निवर्तयाम्यायुघं नद्यायत्र जननाय रायस्तौखा सुप्रजास्त्वाय सुवीर्याय इमा रुद्राय दवसे कवदिने क्षद्वीराय प्रभरामहे मदी यदा सामसद्विपदे चतुपदे विश्वं पुष्टं ग्रामे अस्मिन् ननातुरम् उग्रश्च भीमश्च द्वान्तश्च धुनिश्च सा सद्वांश्चाभियुग्वाच विक्षिपस्वाः अग्निग्गौरदयैनासनिग्गौरदयाग्नेन पशुपतिं कृष्णहृदये न भवं जग्ना सर्वं मनस्ताभ्यानीशानं मन्युना महादेवमन्दः परशव्योन् परशव्येनोग्रं देवभ्यष्टुनावनिष्टुना वसिष्ठानो शृङ्गेनिकोश्याभ्याम् उग्रं लोहितेन मितृगौ सौवृत्येन रुद्रं दौर्वृत्येनेन्द्रं प्रगीडेन मरुतो बलेन शाद्यान्द्रमुदा भविष्यकण्ड्यग्रौ दृश्यन्तः पार्श्वं महादे वस्य कच्छ वस्य वनिष्ठो पशुपतेः पुरी तद श्रीरुद्राध्याय षष्ठौ अध्याय ॐ महाजश्चामे प्रसावश्चामे प्रायादश्चामे प्रसीदश्चामे धीदश्चामे क्रेदश्चामे स्वारश्चामे श्लोकश्चामे श्रवश्चामे श्रुतिश्चामे ज्योतिश्चामे स्वश्चामे यज्ञैनाकल्पन्ताम् प्राणश्चामे पानश्चामे ज्ञानश्चामे सुश्चामे चित्तं चाम आधीतं चामे वाग्चामे मानश्चामे चक्षश्चामे श्रोत्रं चामे दक्षश्चामे बलं चामे यज्ञैनाकल्पन्ताम् ओजश्चामे शश्चाम आत्मा चामे तानुश्चामे शर्म चामे वर्म चामे गा नीचामे स्थी नीचामे पारोद्गौखी चामे शरीरा नीचम आयुश्चामे जरा चामे यज्ञैनाकल्पन्ताम् ज्येष्ठियं चाम आधिपतियं चामे मन्युश्चामे भामश्चामे मश्चामेम्भश्चामे धीमा चामे महिमा चामे वरिमा चामे प्रथिमा चामे वरखिमा चामे द्राघिमा चामे वृद्धं चामे वृद्धश्चामे जगन्येनाकल्पन्ताम् क्षत्रियं चामे श्रद्धा चामे जगच्चामे धानं चामे विश्वं चामे महश्चामे क्रीडा चामे मोदश्चामे जातं चामे जानिख्यामानं चामे
शूक्तं चामे सुक्रेतं चामे यज्ञेना कलपन्दाम् रेतं चामे मृतं चामे यक्ष्मं चामे नामायच्चामे जीवातुश्चामे दीर्घायुत्वं चामे नामितरं चामे भायं चामे सुखं चामे शयानं चामे सुखाश्चामे सुदीनं चामे यज्ञेना कल्पन्दाम् यन्दा चामे धर्ता चामे क्षेमश्चामे धृतिश्चामे विश्वं चामे महश्चामे संविच्चामे यातरं चामे सुश्चामे प्रसूश्चामे क्षीरं चामे लायश्चामे जगन्येना कल्पन्ताम् शं चामे मायश्चामे प्रियं चामे नु कामश्चामे कामश्चामे सौमानादश्चामे भागश्चामे द्राभीणं चामे भद्रं चामे श्रेयश्चामे वासीयश्चामे यासश्चामे यज्ञेना कल्पन्ताम् उच्चामे सूनृता चामे पायश्चामे रसश्चामे ग्रैतं चामे माधु चामे शगदिश्चामे शापीतिश्चामे प्रघश्चामे वृष्टिश्चामे जैतरं चामा औद्भुदियं चामे जगन्येना कल्पन्ताम् रायश्चामे रायश्चामे पुष्टं चामे पुष्टिश्चामे विभुचामे प्रभुचामे पूर्णं चामे पूर्णातारं चामे कुयालं चामे क्षत्तं चामे नं चामे स्वश्चामे जगन्ये नागलपन्तां वित्तं चामे वैद्यं चामे भूतं चामे भविष्यच्चामे सौघं चामे सौपथ्यं चाम रद्धं चामारधश्चामे क्लप्तं चामे क्लप्तिश्चामे मादिश्चामे सुमादिश्चामे जगन्येना कल्पन्ताम् व्रीहायश्चामे जावाश्चामे माघाश्चामे तिलाश्चामे मुद्गाश्चामे खल्लवाश्चामे प्रियङ्गवश्चामे नावश्चामे श्यामा काश्चामे नीलां काश्चामे गोधूमाश्चामे माशूराश्चामे जगन्येना कल्पन्ताम् अस्माचामे मृत्तिकाचामे गिरायश्चामे पर्वताश्चामे शिखादाश्चामे वनस्पतायश्चामे हिरण्यं चामे यश्चामे श्यामं चामे लोहं चामे शीशं चामे त्रपुचामे जगन्येना कल्पन्ताम् अग्निश्चाम आपश्चामे वीरुधश्चाम औघादायश्चामे त्रष्टापच्याश्चामे त्रष्टापच्याश्चामे ग्राम्याश्चामे पशव आरण्याश्चामे वित्तं चामे
वित्तिश्चामै भूतं चामै भूतिश्चामै यज्ञै नाकल्पन्ताम् वासुचामा वासादि वासुचामै वासादिश्चामै कर्माचामै शक्तिश्चामै अर्थश्चामा एमश्चाम इत्याचामै गादिश्चामै यज्ञैना कल्पन्ताम् अग्निश्चाम इन्द्रश्चामै सोमश्चाम इन्द्रश्चामै सविताचाम इन्द्रश्चामै सारस्वती चाम इन्द्रश्चामै ऊखाचाम इन्द्रश्चामै बृहस्पतिश्चाम इन्द्रश्चामै जग्न्यैना कल्पन्ताम् नितरश्चाम इन्द्रश्चामै वारुणश्चाम इन्द्रश्चामै धाताचाम इन्द्रश्चामै त्रष्टाचाम इन्द्रश्चामै मारुतश्चाम इन्द्रश्चामै विश्वैचामै देव इन्द्रश्चामै यज्ञैना कल्पन्ताम् प्रधिवीचाम इन्द्रश्चामै इन्द्रारिक्षं चाम इन्द्रश्चामै यौश्चाम इन्द्रश्चामै सामाश्चाम इन्द्रश्चामै नक्षत्राणि चाम इन्द्रश्चामै दिशश्चाम इन्द्रश्चामै जग्न्यैना कल्पन्ताम् अघ्वंसुश्चामै रश्मिश्चामै दाभ्यश्चामै धीपादिश्चाम उपाघ्वंसुश्चामै तर्जामश्चाम इन्द्र वायवश्चामै मैत्रा वारुणश्चाम आश्विनश्चामै प्रतिप्रस्थानश्चामै शुक्रश्चामै मन्धीचामै यज्ञैना कल्पन्ताम् आग्रयणश्चामै वैश्वदेवश्चामै ध्रुवश्चामै वैश्वानरश्चाम इन्द्राग्नश्चामै महावैश्वदेवश्चामै मार्त्वतीयाश्चामै निकैवल्यश्चामै सावित्रश्चामै सारस्वतश्चामै पाक्नीवादश्चामै हारियौजानश्चामै जग्न्यैना कल्पन्ताम् सूर्यश्चामै चामसाश्चामै वायव्या नीचामै द्रौणाकालाकश्चामै ग्रावाणश्चामै दीखावाणै चामै ऊतवृच्चाम आधावणीयश्चामै वेदिश्चामै बारायश्चामै वव्रतश्चामै स्वगाकारश्चामै यज्ञैना कल्पन्ताम् अग्निश्चामै घर्मश्चामैर्कश्चामै ऊर्जश्चामै प्राणश्चामै स्वामेदश्चामै प्रथिवीचामै दिदिश्चामै दिदिश्चामै द्यौश्चामैङ्गुलायः सत्वरयौ दिदिश्चामै यज्ञैना कल्पन्ताम् प्रेतं च मारेतावश्चामै तापश्चामै संवत्सरश्चामै हौरात्रै उर्वृष्टिवै बृहद्रथं तरै चामै यज्ञैना कल्पन्ताम् एकाचामै तिस्रश्चामै तिस्रश्चामै पञ्चजामै पञ्चजामै सप्तजामै सप्तजामै नवचामै नवचाम एकादशचाम एकादशचामै त्रयोदशचामै त्रयोदशचामै पञ्चदशचामै पञ्चदशचामै सप्तदशचामै सप्तदशचामै नवदशचामै नवदशचाम एकविद्धं सदिश्चाम एकविद्धं सदिश्चामै त्रयोः विद्धं सदिश्चामै त्रयोः विद्धं सदिश्चामै पञ्चविद्धं सदिश्चामै पञ्चविद्धं सदिश्चामै सप्तविद्धं सदिश्चामै सप्तविद्धं सदिश्चामै नवविद्धं सदिश्चामै नवविद्धं सदिश्चाम एकतृग्गं सश्चाम एकतृग्गं सश्चामै त्रयस्तृग्गं सश्चामै यज्ञैना कल्पन्ताम् चतुर्थश्चामेष्टौ चमेष्टौ चमे द्वादश चमे द्वादश चमे षोडश चमे षोडश चमे विघ्नौ सदिश्चामे विघ्नौ स
ॐ श्री रुद्र जाप्ये सप्तमोऽध्यायः ॐ चम्बाचं प्रपद्यै मनौ यजोः प्रपद्यै शाम प्राणां प्रपद्यै चक्षुः श्रोत्रं प्रपद्यै वायौ यः सहोजौ मयि प्राणापानौ जन्मै छिद्रं चक्षुभौ हृदयस्य मनसौ वाति तृणं बृहस्पतिर्मै तद्ददातु षण्णौ भवतु भुवनस्य स्पतिः ॐ भूर्भुवस्व तस्सवितुर्वरेण्यं भर्गौ देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ गायानश्चित्रा भुवदूति सदा व्रतः सखा कया सदिष्टया व्रता तस्मा सत्यो मदानां मघौष्टौमश्च दन्दसः दृढाति दारुदेवशु अभीकुणा सखीनामविता जरित्रीणां शतं भवाश्यूतिभिः तयास्तन्नौत्यः विप्रमन्दसे व्रखन् तयास्तौ तृभ्य आभरौ इन्द्रौ शिष्य राजवीम् षण्णौ वस्तुतिपदे षञ्जतुपदे षण्णौ मित्रः शम्बरुणा षण्णौ भवत्यजमा षण्ण इन्द्रौ बृहस्पति षण्णौ विष्णुरुक्रमः षण्णौ वातः पवदाग्निषण्णस्ततौ सूर्यः षण्णः कनिकृतकृद्दैवः प्रजन्यौ अभिवरेहतौ अहानिशं भवन्तु नः शग्नौ रात्रिः प्रतिधीयतां षण्ण इन्द्राग्नी भवदामवोभिः शन्न इन्द्रा वरुणा रातहव्य शन्न इन्द्रा पूखणद्वाजसातौ शमिन्द्रा सोम सुविदाय संयोः शन्नौ मे वीरविष्ट आपौ भवन्तु पीतये शन्नौ रविश्रवन्तु नः शौना प्रतिविनौ भवान् वृक्षराणि वेशनी यक्षानः शर्मशप्रधा आपौष्टामयो भुवस्तानौर्जै दधातनं मैरणाय जक्षसै गौवः शिवतमौ रसस्य भाजदैहना उषदीरिव मातरं प्रश्नहारङ्गमामवो यशिक्षयाय जिन्वथौ आपौ जन यथा जनः
शांतिरंदर्शघं शांतिः हृदि शांतिरापः शांतिरौषधयः शांतिः वनस्पतयः शांतिर्विश्वे देवाः शांतिर्ब्रह्म शांतिः सर्वघं शांतिः शांतिरेव शांतिः श्यामा शांतिरेधि प्रदेवघं हमामि तस्य मा चक्षुरा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुरा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुरा समीक्षामहे प्रदेवघं हमाज्योक्ते शन्द्रसि दिव्या संयोक्ते शन्द्रसि दिव्याशं नमस्ते हर्षे शौचिके नमस्ते अस्तजिके अन्यार्थे अस्मत्तपन्तु हैतयः पावको अस्मद्भिद्गौ शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयज्ञवे नमस्ते भगवन्नस्तु यदा स्वसमीयसे यतो यदा समीयसे ततो नौ अभयं कुरु शं नः कुरु प्रजाभ्यो वयं नः पशुभ्यः सुमित्रियान आपौ खदयः शन्तु दुर्मित्रियास्तस्मै शन्तु युष्मन् वैष्टियं द्वयं दिक्मः चक्षुर्देव इदं दुरुस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतघ्नौ स्मृणुयाम शरदः शतं बभ्राम शरदः शतमदीना श्याम शरदः शतं भूयिश्च शरदः शदा ॐ श्री दुर्गाप्येयष्टमोऽध्यायः ॐ स्वस्ति ना इन्द्रो गर्गस्रावाम् स्वस्ति नः भूः विश्ववीराः स्वस्ति नस्तार्क्ष्यौ वारिष्ठानैः स्वस्ति नौ वाशवादर्दधातो ॐ पायाः पृथिव्यां पायौ खदि कृपायौ दिव्यं तारिक्ष्यै पायौ पायस्वदी प्रदिश शन्तौ मह्यम् ॐ विष्णौ रणारामासि विष्णोः स्तब्धेस्थौ विष्णोः शूरासि विष्णोः ध्रुवंषि वैष्णवमासि विष्णवेत्ला ॐ अग्निर्देवदाह्वादौ देवता सूर्यौ देवता चन्द्रमा देवता वशवौ देवता रुद्रा देवता द्वितीया देवता मरुतौ देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रौ देवता वरुणौ देवता चत्वारि शृङ्गत्रयो अश्वपाद द्वे शीरके सप्तास्ताशौ त्रिधा बद्धौ रखवौ गौरवीतिमहौ देवौ मृत्याङ् आविवेश ॐ नमः शम्भव यचमयो भव यच नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च ॐ अदिदिव्यौरदितिरन्तरिक्षमदितन्मा सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजन अदिदुर्जातमदिदुर्जनित्वम् दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्वाय सशाधौ जीवशरदशतम् ॐ द्यौः शान्तिरन्तरिक्षघौ शान्तिः पृथिवी शान्तिरापौ शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वघ्नौ शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि इति स्वस्ति प्रार्थना श्रीरस्तो कल्याणमस्तौ शुभं भूयात् ॐ मा कृष्णै नरजसा वर्धमानौ निवेशयन्नमृतं मृत्युं च हिरण्ययेन सवितारथेन देवो त्रिभुवनानि पश्यन् ॐ सूर्याय नमः ॐ इमं देवा असपत्नघ्नौ सुभद्रम्
महादेव क्षत्राय महादेव ज्येष्ठ्याय महादेव जानराज्या इन्द्रशीन्द्रियाय इमा मुखिया पुत्र मा मुख्यै पुत्र मश्यै विषये खवोमि राजा सोमोऽस्माकं ब्राह्मणानग्नुराजा ॐ चन्द्राय नमः ॐ अग्निर्मूर्धादिवः भगवतिः पृथिव्या अयम् अपाग्नुरेदाग्नुषिजन्वति ॐ भौमाय नमः ॐ उद्दिश्याग्ने प्रतिया ग्रहित्वा निष्ठापूर्ति शब्दं स्वरेधामयं च अस्मिन् सागस्ते अद्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत ॐ बुधाय नमः ॐ बृहस्पते अतियदर्जो अर्हाद्युमद्विभा तिक्रतुमद्यलेखून् यद्वीरयच्छव शरत प्रदात तदस्मा शुद्रवीणं धेहि चित्रम् ॐ बृहस्पते नमः ॐ मन्नात् परिश्रुतौ रसं ब्रह्मणाद्यपिबत शत्रं पयः सोमं प्रजापतिः ददेन सत्यमिन्द्रियं नितानग्नो शुक्रमन्धस इन्द्रशीन्द्रियमिदं पयोमृतं मधु ॐ शुक्राय नमः ॐ शं नौ देवीरविष्ट आपो भवन्तु पीतये संयोरविश्रवन्तु नः ॐ शनीश्चराय नमः ॐ काण्डात् काण्डात् प्ररोहन्ति परुगः परुगस्तरी एवानो दूर्वे प्रतनु सहस्रेण सतेन च ॐ राहवे नमः ॐ केतुं कृण्वन्नकेतयवे केशोम् मज्जा अपेशसे सामुखद्विरजायथा ॐ केतवे नमः ॐ अग्नेर्जनित्रमशिव्रगणोस्तौरुष्यायुरसि पुरूर्वाशी गायत्रेण त्वा छन्दसा मन्थानि त्रैष्टुभेन त्वा छन्दसा मन्थानि जागतेन त्वा छन्दसा मन्थानि ॐ मुन्थाय नमः ॐ श्रीशुभं भवतु कल्याणमस्तु ॐ श्री ॐ श्री ॐ श्री शिवार्ती नमोऽस्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः ॐ जय गङ्गाधर हर शिव जय गिरिजाधीश शिव जय गौरीनाथ त्वं मां पालय नित्यं त्वं मां पालय शम्भो कृपया जगदीश ॐ हर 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 महादेव कैलासे गिरिशिखरे कल्पद्रुम विपणे शिवकल्पद्रुम विपणे गुञ्जति मधुकरपुञ्जे गुञ्जति मधुकरपुञ्जे कुञ्जवने गणे कौकिलकौजति खैलित हंसावलिललितां शिवहंसावलिललिता रचयति कलाकलापं रचयति कलाकलापं नृत्यति मुदशयिता ॐ हर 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 महादेव तस्मिन् ललितसुदेशे शालामणिरचिता शिवशालामणिरचितां तन्मध्ये हर निकटे तन्मध्ये शिवनिकटे गौरी मुदशयिता
क्रीडां रचयति भूषां रंजति निजमीशं शिवरंजित निजमीशं इंद्रादिकशुरसेवित ब्रह्मादिकशुरसेवित प्रणमति ते शीर्षं ओम हर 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 महादेव विभुदवघोर्बहु नृत्यति हृदये मुदशहिता शिवहृदये मुदशहिता किन्नर गायन कुरुते किन्नर गायन कुरुते सप्तस्वरसहिता धिनकत थै थै धिनकत मृदङ्गवादयते शिव मृदङ्गवादयते क्वण क्वण ललिता वेणु क्वण क्वण ललिता वेणु मधुरं नादयते ओम हर हर महादेव ऋण ऋण चरणे रचयति नूपरमुज्ज्वलितं शिवनूपुरमुज्ज्वलितं चक्रावर्ते भ्रमयति चक्रावर्ते भ्रमयति कुरुते तं धिगतां तां तां लुपचुपतालं नादयते शिवतालं नादयते अंगुष्टांगुलिनादं अंगुष्टांगुलिनादं लाश्यगतां कुरुते ओम हर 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 महादेव कर्पूरद्युति गौरं पञ्चाननशयितं शिव पञ्चाननशयितं त्रिनयन शशिधर मौली त्रिनयन शशिधर मौली विषधर कंठयुतं चंदर जटा कलापं पावक युत भालं शिव पावक शशि भालं डमरु त्रिशूल पिनाकं डमरु त्रिशूल पिनाकं करद्रत कग्र कपालं ओम हर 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 महादेव शंखं निदानं कृत्वा जल्लरी नादयते शिव जल्लरी नादयते नीरावजयते ब्रह्मा नीरावजयते विष्णु वेदरचां पदते इति मृदु चरण सरोजं हृदि कमले धृत्वा शिवरिदि कमले धृत्वा अवलोकयति महेशं शिवलोकयति सुरेशं ईशं यदि नृत्वा ओं हर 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 महादेव रुण्डे रचयति मालां पन्नगमुपवीतं शिवपन्नगमुपवीतं वाम विभागे गिरिजा वाम विभागे गौरी रूपं अति ललितं सुंदर सकल शरीरे कृतभस्माभरणं शिवकृतभस्माभरणं इति वृषभध्वज रूपं हर शिव शंकर रूपं तापत्रयहरणं ओम हर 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 महादेव ध्यानं नारदि समये हृदये इति कृतवा शिव हृदये इति कृतवा रामं त्रिजडानाथं शंभुं त्रिजडानाथं ईशं यदिनत्वा संगीतमेवं प्रतिदिन पठनं यत्कुरुते शिवपठनं यत्कुरुते शिवसायुज्यं गच्छति हर्षायुज्यं गच्छति भक्त्या यश्रणुते ओं हर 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 महादेव जय गंगाधर हर शिव जय गिरिजाधीश शिव जय गौरीनाथ त्वं मां पाल नित्यं त्वं मां पाल शंभो कृपया जगदीश ओम हर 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 महादेव नमामीशमीशान निर्वाण रूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं अजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेहं निराकार ओंकार मूलं तुरीयं गिरा ज्ञान गोति तमीशं गिरीशं करालं महाकाल कालं कृपालं गुणागार संसार पारं नतोहं तुषाराद्रिशंकाश गौरं गंभीरं मनोभूतकोटि प्रवासी शरीरं
स्कंधो विकल्लो निडिह चारु गंगा लसत बाल बालेन्दु कंठे भुजंग चलत कुंडलम शोभ्र नेत्रम विशालम प्रसन्नाननम नीलकंठम दयालम मृगाधीश चरमांबरम मुंडमालम प्रियं शंकरं सर्वनाथं भजामि प्रचंडं प्रकष्टं प्रगल्भं नरपरेशं अखंडं अजं भानुकोटि प्रकाशं त्रयशूल निर्मूललं शूलपाणिं भजेयं भवानीपतिं भावगम्यं कलातीत कल्याण कल्पांतकारी सदा सज्जनानंद दाता पुरारी चिदानंद संधो अमोवापहारी प्रसीद प्रसीद प्रभो मन्मथारी नयावत उमानाथ पादारविंदम भजंती अलोके परिवा नराणम नकावशुकं शांति संतापनाशं प्रसीदः प्रभो सर्वभूता दिवाशं न जानामि योगं जपं नैव पूजां नतोहं सदा सर्वदा संभूतोऽभ्यं जरा